प्रजापतीभ्यां व्यूहति प्रतिष्ठा वा अनुष्टुप् अन्नं वा तस्प्रतिष्ठित्यै अन्नाद्यस्यावलुभ्यै प्राचीं जुहूहति जातानेव भ्रातृव्यान् प्रनुदते। प्रतीचीमुपभृतं निश्यमानानेव प्रतिनुदते स विसूच एवापोह्य सपत्नान् यजमानः अस्मिन् लोके प्रतिष्ठति। द्वाभ्यां विप्रतिष्ठो हि वसुभ्यस्वादित्येभ्यस्त्वेभ्यस्त्वेभ्यः यथा यजदेवैतद् शुक्रस्तरमनक्ति इमे वै लोकाः शुचः यजमानस्त्रस्तरः यजमानमेव तेजसानक्ति त्रेधानक्ति त्रिय इमे लोकाः एभ्य एवैनल्लोकेभ्यो नक्ति अभिपूर्वमनक्ति अभिपूर्वमेव यजमानं तेजसानक्ति अत्तगं रिहानादित्याः तेजो वा आज्यं यजमानस्त्रस्तरः यजमानमेव तेजसानक्ति दियन्तु वय इत्याह वय एवैनं।